चक्रत्र विद्वापरिदशदशा तमेवं विद्वान् औदयवति नान्यस्पन्दाय नाय विद्यते यज्ञेन यज्ञमय सन्तदेवा तानि धर्माणि तदनान्यतम् ते अनागं मयिनानसजन्ते यत्र पूर्वे साध्या सन्ति देवा अभ्यर्थम्भूतपृथिवीगताश्च विश्वकर्मणः समवर्तदाति पश्यत्वष्टा विदधध्रुवमेति तत्पुरुषमाजानाग्रे वेदाहमेदं पुरुषन्महान्तम् आदित्यवर्मं तमदस्तु काले तमेवं विद्वानोदयभवति नान्यः पन्था विद्यते यनाय प्रजापतिस्तरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् वेदतः यो देवेभ्यः आदपति यो देवानाः पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रजायत्थाम्मने विगन्धाम्मन् जनयन्तः देवा अग्ने तदब्रुवन् विश्वैगन्धाः नमो विद्य तस्य देवा संवदे वीश्वैश्च लक्ष्मीश्च पत्योः अघोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याप्तम् विश्वं मनिजान अभं मनिजान सर्वं मनिजान ओम ओम हिरण्यवर्णां हरिणीं तां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां मावः जातवेदो लक्ष्मीमनपगात् हिरण्यस्यां हिरण्यं विन्देयं गावश्वं पुरुषानहम् अश्वपूर्वां गतमध्यां हस्तिनाथा प्रबोधिनी श्रियं देवीमुपविधये श्रीमादेवी विशतां कांसो स्मितां हिरण्यप्राकाराम् आर्तां चलन्तीं तृप्तिं तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपविधये श्रियां चन्द्रां रसां यशसा ज्वलन्तीं श्रियं लोके देवदुष्टमुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीमेन शतां त्वां प्रणे आदित्यवर्णे तपसोऽधि धातु वनस्पतिस्ता वृक्षोदबिल्वः तस्य फलानुतपसानुधन्तु मायान्तराया च भायाः लक्ष्मीम् उपैतु मां देवस्सखा कीर्तिचा मणिनः सह प्रादुर्भूतो सुरास्तेऽस्मिन् कीर्तिवृद्धिं ददातु मे शुद्धिपाशामलां श्रेष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूति वसंवृद्धिं च सर्वं निर्वृदवे गृहात् गन्धद्वारां धराधर्षां नित्यपुष्टं करीशिनीम् ईश्वरीं सर्वभूतानां तामिहोपव्यये श्रियां मनसा काममापूर्तिं वाचा मध्यसहीमहि पशूनां रूपमन्यस्य मयि श्रीश्रेतां यशा कर्धमेना प्रजाभूता मयि सम्भव कर्दमा श्रियं भासय मे कूले मातरं पद्ममालिनीम् आपस्वजं तु स्निग्धानि चिक्रीता वसमे गृहे निशं देवीं मातारं श्रियं भासय श्रीमते नारायण नारायणपुष्पालिंगोत्तर शेतरामात्र भूयान्दर्पयामि धूपमाग्रापयामि मूर्धानन्दिवैः ईश्वरमासन्नाभक्तदेवाः सुगन्धपर्णधूमाग्रापयामि धूपानं दीपं दर्शयामि उद्देः कृष्णजातवेदपत्निषट्मम पशो गच्छजीवनञ्जलिशोभिष आगमनि धूपदीपां नन्दुदागमने समर्पयामि नैवेद्यम् परिहिच्य शोषणादहनाभवनाञ्चोद्य श्रीसुर्भद्राङ्कस्य यदा भगवनानिकेतम्बाफलान्निकेतयामि ओम अहं विश्वः ओम प्राणोपधानवेनदन्तपादाः मध्ये मध्ये पाणिमुत्रावयनस्तवक्षालभागभक्षालः गन्धो समर्पयामि मंगलराजन
ఆ తల్లి బాలుని బయలును రామ రఘురామలాలి నా పాలి సీతాచమేతలాలి హరే రామ రామ లాలి అని ఎట్లు జనులు పాడేరు లాలి வரங்களை கொள்ளாமல் போகாத இத்தேபுரை கொள்வானந்த எத்தாய்க்கு வேற இடவிலக்கம் உந்தன்னோரத்தோரையா உனக்கு நாம ஏற்றோம் மத்தை நமங்க வங்கல் மாத்தேடோரும்பாவாய் வங்கக்கடல்களை இன்பவாதவனையே அவனை திங்கள் நிறமகத்து சேரையார் என்று அங்கப்பற கொண்ட வார்த்தை அணிபுடுவே பயங்கமன தன்னறியல் தருகிறான் கோது சொன்ன செங்கத்தனவாரப்பதும் தப்பாவே இங்கு இப்பது ஜெயிப்பார் இரு வாழ்வழைப்பார் செங்கல் நிறமத்திரமாளால் எங்கன் நிபுணர் திம்பருவாய் வங்கக்கடல்களை இன்பவாதவனையே திங்கள் நிறமகத்து சேரையார் என்று அங்கப்பற கொண்ட வார்த்தை அணிபுடுவே பயங்கமன కొడుక నీ ఒక్క నిమిషంబు పవలించరా అల్లరి గోపాము వచ్చే నా తండ్రి గోపాల పవలించరా రామ రఘురామలారి మా పాలి సీతాలారి హరే రామ రామలారి అని పాడేరులారి పామేల వచ్చునమ్మ చేసుండు పానుపై ఉండగాను పామున నెరుగునమ్మ భూతల్లి పామున నెరుగునమ్మ రామ రఘురామలారి మా పాలి సీతా సమేతలారి హరే రామ